संशयोच्छेदी परोक्षार्थस्य दर्शकम् सर्वस्य लोचनं शास्त्रम् यस्य नास्त्यन्ध एव सः। अयि अध्ययनशीलाः नित्यं शास्त्रावगाहने लीनाः संस्कृतकार्यक्रमेभ्यः दत्तावधानाः विद्वांसः श्रोतारः संस्कृत जगतः प्रसिद्धे एतस्मिन् साप्ताहिकी कार्यक्रमे अहं ऋचा झा सादरं सश्रद्धं च स्वागतं करोमि। प्रियाः श्रोतारः, जानन्ति एव भवन्तः साप्ताहिकी कार्यक्रमस्य प्रत्येकस्मिन् अंके ज्ञानवर्धनाय प्रस्तूयते सुभाषितमेकं न केवलं ग्रन्थाधारितस्य ज्ञानस्य वर्धनाय अपितु अनुभववर्धनाय अत्यन्तम् उपयोगि भवति एतत् सुभाषितम्। आगच्छन्तु तर्हि शृण्मः अस्य कार्यक्रमस्य प्राणभूतम् अद्यतनं सुभाषितम् यच्च प्रस्तौति अस्माकं सहयोगी डॉक्टर रूपलालः। युक्तियुक्तं वचो ग्राह्यम् बालादपि शुकादपि अयुक्तमपि न ग्राह्यम् साक्षादपि बृहस्पतिः। अर्थात समुचित तथ्य अथवा कोई बात बालक द्वारा तथा शुक द्वारा भी ग्रहण कर लेना चाहिए, परंतु अनुचित तथ्य अथवा कोई बात साक्षात देवगुरु बृहस्पति द्वारा प्रतिपादित भी ग्रहण नहीं करना चाहिए। अहो, अति सुंदरम्। अयि श्रोतृवृन्दाः, सम्प्रति अग्रेसरामः प्रसङ्गप्रभागं प्रति, यत्र अद्य मातुः लक्ष्म्याः भावपूर्णं स्तवनं विदधाति अस्मदीयः सहयोगी नरेन्द्रदत्त सेमवालः। अंगं हरे पुलकभूषणमाश्रयन्ती भृङ्गाङ्गने मुकुला भरणं तमालम् अंगीकृताखिल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गल देवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहिता निगता गतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर संभवाया। अद्भुतं खलु श्रीमच्छङ्कराचार्य विरचितं कनकधारा स्तोत्रम्। सम्मान्याः श्रोतारः, साप्ताहिकी वार्ता प्रभागे संसारे यथा कर्म एव फलम् यत् किमपि आप्यते सांसारिकैः तत् तदेव संक्षिप्य अत्र प्रदर्श्यते। साम्प्रतं साप्ताहिकी वार्ताः आदाय उपस्थिता अस्ति सुषमा शर्मा। कृषकेभ्यः ऋतुकालावधौ उर्वरकाणां कृते लक्षोत्तरकोट्यधिकरूप्यकाणां शैथिल्यप्रदानाय केन्द्रेण घोषणा एका विहितास्ति। प्रशासनेन IT हार्डवेयर इत्यस्मै उत्पादन प्रोत्साहन योजनायाः द्वितीय चरणम् अनुमोदितमस्ति। ऋतुविभागेन आगामिषु 5 दिवसेषु पूर्वोत्तरराज्येषु भीषणवृष्टेः सम्भावना अभिव्यक्तास्ति। प्रधानमन्त्री श्री नरेन्द्र मोदी जापान पापुआ न्यूगिनी ऑस्ट्रेलिया देशीय यात्रायाः प्रस्थितोऽस्ति। प्रधानमन्त्रिणा ओडिशायाम् 8,000 कोट्यधिक बहवः रेल परियोजनाः लोकाय समर्पिताः। अर्जुन राम मेघवाल नूतन विधिमन्त्री नियुक्तोऽस्ति।
प्रियाः श्रोतारः, साप्ताहिकी वार्ताभिः जागतिक घटना विषये ज्ञात्वा अनन्तरं पुनः उपस्थिताहं ज्ञान विज्ञान प्रभागान्तर्गतम् एकं साक्षात्कारमादाय अस्माभिः साकं संवादाय उपस्थितोऽस्ति अस्माकं सहयोगिना सुरेशचन्द्र शर्मणा सह जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य कुलपतिः प्रोफेसर रामसेवकः दुबे। प्रियाः विद्याधराः श्रोतृवर्याः, संस्कृत साप्ताहिकी इति कार्यक्रमस्य ज्ञान विज्ञान प्रभागे एकवारं पुनः समेषाम् अभिनन्दनम्। मित्राणि, यथा भवन्तः जानन्ति यत् एतस्मिन् प्रभागे ज्ञान विज्ञान संस्कृत संस्कृतिधारिणः अतिथि महोदयाः स्वीय आशिषा ज्ञान प्रवाहेण च अस्मान् अनुरञ्जयन्ति। एतस्मिन् क्रमे अद्य आकाशवाण्याम् अस्माभिः सह समुपस्थिताः सन्ति वेदान्त शास्त्रज्ञाः, नैकैः पुरस्कारैः सभाजिताः, जयपुरस्थस्य जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य कुलपति पदासीनाः मान्याः प्रोफेसर रामसेवक दुबे वर्याः। दुबे महाभागानाम् एतस्मिन् संवाद प्रभागे आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। आकाशवाण्याः सर्वेषां श्रोतॄणां कृते मम प्रोफेसर रामसेवक दुबे कुलपतेः जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य नमस्काराः। मान्यवर्याः, कार्यक्रमस्य एतस्य प्रारम्भिके अंशे प्रश्नः यत् यथा सर्वे जानन्ति यत् एषा संस्कृत भाषा समेषां भाषाणां जननी दैवभाषा रूपेण पूज्यते च। अतः एतस्याः दैवभाषायाः संस्कृत भाषायाः अभ्युदयाय प्रचाराय प्रसाराय च अस्माभिः किं करणीयं तद्विषये कृपया ज्ञापयन्तु। समीचीनं ते प्रश्नः। सम्प्रति संस्कृत भाषायाः अभ्युदयाय प्रचाराय प्रसाराय किं करणीयम् अस्माभिः, अथ च संस्कृत भाषायां ये शास्त्राणि सन्ति तेषां लोकोपकाराय कथम् उपयोगः भूयात् इदमपि विचारणीयं वर्तते। अस्य कृतेपि अस्माकं संस्कृत समुपासकानाम् अति महत्वपूर्णं दायित्वं वर्तते। अतश्च सर्वैः अस्माभिः संस्कृत भाषायाम् एव सदा वार्ताकार्या, बालकेषु युवकेषु च इयं प्रेरणा दातव्या यत् ते संस्कृत साहित्यं पठन्तु, संस्कृत भाषायाम् आकाशवाणिना प्रसारिताः वार्ताः शृण्वन्तु, तथा च विद्यालयेषु सततम् अस्य विषये शिक्षकाणां सहयोगं प्राप्नुवन्तु। अहो, भवद्भिः सम्यक्तया ख्यापितः एषः विषयः। महोदयाः, सम्प्रति प्रश्नः यत् भवन्तः तु वेदान्त शास्त्रज्ञाः, वेदान्त क्षेत्रे भवद्भिः नैके उपलब्धयः अपि समधिगताः सन्ति। सम्प्रति ज्ञातुमिच्छामः यत् वेदान्तः किं भवति, तस्य माहात्म्यं किम् इति विषये शास्त्रवचनं कृपया उपस्थापयन्तु। साधु पृष्टं भवता वेदान्त दर्शनस्य माहात्म्यं। वस्तुतस्तु संस्कृत वाङ्मये यद्यपि बहूनि शास्त्राणि सन्ति, परन्तु वेदान्त शास्त्रस्य तावत् अनिर्वचनीयं माहात्म्यं वर्तते। तत्र एका जिज्ञासा भवति यत् किं तावद् वेदान्तोनाम्। अत्र आचार्यः वदति वेदान्तोनाम् उपनिषत् प्रमाणं शारीरिक सूत्रादीनि च, अर्थात् सर्वाः उपनिषदः तथा च वादरायणाचार्य कृतानि सर्वाणि ब्रह्मसूत्राणि, अथ च महाभारतस्य युद्धे रणक्षेत्रे यदा अर्जुनः व्यामोहं गतः तदा भगवता श्रीकृष्णेन उपदिष्टं गीताशास्त्रम्। अस्य शास्त्रवाङ्मयस्य प्रस्थानत्रयीरूपेण प्रसिद्धिरस्ति। अनेन वेदान्तशास्त्रेण जनानां दुःखनिवृत्तिर् तथा भगवतः श्रीरामस्य शरणागतिः भवति। मानवजीवनस्य इदमेव परमं लक्ष्यं मनीषिणः वदन्ति। अस्तु महोदयाः, सम्प्रति ज्ञातुमिच्छामः यत् भवतां विश्वविद्यालये वेदान्तशास्त्रं कथं केन प्रकारेण च पाठ्यते, अद्वैत विशिष्टाद्वैत इत्यादि विषयाणाम् अध्यापनविषये कृपया ज्ञापयन्तु। सम्प्रति जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयेपि संस्कृत भाषायाः प्रचाराय प्रसाराय सर्वे आचार्याः सन्नद्धाः। अस्मिन् विश्वविद्यालयेपि वेदान्त विभागः वर्तते। तस्मिन् विभागे
अद्वैत विशिष्टाद्वैत अथ च सांख्योग मीमांसादि द्वादश दर्शनानां शिक्षा दीयते। आचार्याः डॉक्टर महेश शर्माणः अस्य दर्शन विभागस्य अध्यक्षाः वर्तन्ते। ते तु अहर्निशं संस्कृत भाषायाः अथ च वेदांत शास्त्रस्य प्रचाराय प्रसाराय सन्नद्धः। महान् आमोदस्य विषयोऽयं यत् खलु दर्शन विभागेन अस्मिन्नेव मासान्ते एका त्रिदिवसीया राष्ट्रिया संगोष्ठी आयोजितमस्ति। तत्र देशतः विदेशतः वा बहवः आचार्याः समागमिष्यन्ति। तथा वेदांत शास्त्रे जगद्गुरु रामानन्दाचार्यस्य दर्शन संसारः इति विषयमधिकृत्य विदुषां सम्मेलनं तथा च व्याख्यानानाम् आयोजनम् अथ च शोधपत्राणां वाचनं भविष्यति। अनेनापि संस्कृतभाषायाः प्रचारः प्रसारः भविष्यति। महाभागाः कार्यक्रमस्य एतस्य अन्तिमे अंशे प्रश्नः यत् सामान्यजनेभ्यः विशेषतः युवछात्रेभ्यः भवतां सन्देशः उपदेशो वा कः येन सारल्येन धर्मपालने समर्थाः भवितुं शक्नुमः। छात्राणां कृते अस्माकं सन्देशः उपदेशो वा एवमेवास्ति यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। संस्कृत भाषा ज्ञानं विना आत्मज्ञानं नैव भवितुमर्हति। भारतदेशस्यापि ज्ञानं नैव भवितुं शक्यते। भारतस्य सनातन धर्मस्य विषयेपि नैव ज्ञातुं शक्यते। अतश्च स्वस्य विषये स्वस्य देशस्य विषये धर्मस्य धर्माधर्मस्य वा विषये यदि कश्चित् ज्ञातुमिच्छति तत्तु संस्कृतेन विना न सम्भवति। अतश्च संस्कृताध्ययनम् अवश्यमेव विधेयम्। जयतु संस्कृतं जयतु भारतम्। आकाशवाण्याः सर्वेषां श्रोतॄणां देशस्य संस्कृतानुरागिणां भवतां कृतेपि जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयस्य अयं कुलपतिः नाम्ना प्रोफेसर रामसेवक दुबे भूयो भूयः प्रणमति। मान्यवर्याः संस्कृतभाषायाः विशेषतः वेदान्तशास्त्रविषये ख्यापितैः भवद्वचनैः वयं धन्याः। भवच्चरणयोः अभिनन्दनकुसुमाञ्जलिं समर्पयामः। एतस्मै संवादाय पौनः पुन्येन वारं वारं हार्दाः धन्यवादाः सादरं प्रणामाः। मन्येऽहं यत् अनेन संवादेन भवन्तः सर्वे निश्चप्रचमेव लाभान्विताः भविष्यन्ति। अयि रसिकाः श्रोतारः आगच्छन्तु संस्कृत दिग्दर्शन प्रभागे यत्र विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति अस्मदीयः सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयस्य देवप्रयागस्थे रघुनाथकीर्ति परिसरे शुक्रवासरे धर्मसम्राट स्वामी करपात्रे स्मृति व्याख्यानम् आयोजितम्। अन्तर्जालमाध्यमेन आयोजिते व्याख्याने डॉ मणिद्रविड़ शास्त्रिणः ईशावास्योपनिषदः वेदार्थ परिजातभाष्यस्य परिशीलनम् इति विषये सारपूर्णं व्याख्यानम् उपस्थापितवन्तः। कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य संस्कृत भारत्याः च संयुक्त तत्त्वावधाने शुक्रवासरे एकदिवसीया वाक्यार्थसभा समायोजिता। अस्यां वाक्यार्थसभायां विषयद्वये वाक्यार्थविचारः संजातः। संस्कृत संस्कृति विकास संस्थानम् अथ दिल्ली विश्वविद्यालयस्य लक्ष्मीबाई महाविद्यालयः च जून मासे 9-10 च दिने अन्ताराष्ट्रियं संस्कृत विदुषी सम्मेलनम् आयोजयिष्यतः। अस्मिन् सम्मेलने संस्कृतस्य भारतीय संस्कृतेः च परिप्रेक्ष्ये नारी दिशा दशा चेति विषये चर्चा भविष्यति। बिहारस्य दरभंगा जनपदस्थे कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालये आगामिने शुक्रवासरे पर्यावरण संरक्षणमिति विषये राष्ट्रिया संगोष्ठी आयोजयिष्यते। अस्यां संगोष्ठ्यां प्रतिभागितायै पञ्जीकरणाय रविवासरः अन्तिमोऽवधिः वर्तते। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति कामयामहे। प्रियाः श्रोतृजनाः, अधुना अस्ति क्रमः बालवल्लरी प्रभागस्य। अयि मे प्रिय बालाः, भवतां मनीषा नितान्तम् उत्साह परिपूर्णा सूक्ष्मा तरुणा च भवति। अतः सुधीनां भवतां वैचारिक शक्तेः सर्वतः समुदयाय सन्दर्भेऽस्मिन् प्रहेलिकया सह उपस्थिता अस्ति डॉक्टर साधना शर्मा। बालाः कथं सन्ति? अद्य अहम् एकां प्रहेलिकां स्वीकृत्य भवतां समक्षे उपस्थिता अस्मि।
प्रहेलिका वर्तते वदतु तादृशं वस्तु जागृते तत् तिष्ठति निद्रायां च पतति। पुनः वदामि, वदतु तादृशं वस्तु जागृते तत् तिष्ठति निद्रायां च पतति। सम्यक् उत्तरम् अस्ति नेत्रपलकम् अर्थात् पक्ष्म। प्रियाः सहृदयाः श्रोतारः, बालवल्लरी प्रभागानन्तरम् अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वेतालः श्रावयति संस्कृत हिन्दी पंजाबी भाषासु कतिचन वाक्यानि। प्रथमं वाक्यमस्ति श्रीमद् भगवद गीता महाभारतात् उद्धृता अस्ति। पहला वाक्य है श्रीमद् भगवद गीता महाभारत से उद्धृत है। पंजाबी में श्रीमद् भगवद गीता महाभारत तो लिखी गई है। द्वितीयं वाक्यमस्ति महाभारतस्य भीष्म पर्वणि गीतायाः उपदेशः प्राप्यते। दूसरा वाक्य है महाभारत के भीष्म पर्व में गीता का उपदेश प्राप्त होता है। पंजाबी में महाभारत दे भीष्म पर्व विच गीता दा उपदेश प्राप्त होंदा है। तृतीयं वाक्यमस्ति श्रीमद् भगवद गीतायां 700 श्लोकाः सन्ति। तीसरा वाक्य है श्रीमद् भगवद गीता में 700 श्लोक हैं। पंजाबी में श्रीमद् भगवद गीता विच 700 श्लोक हन। चतुर्थं वाक्यमस्ति भगवता श्रीकृष्णेन अर्जुनाय कुरुक्षेत्रे गीतोपदेशः प्रदत्तः। चौथा वाक्य है भगवान श्री कृष्ण ने अर्जुन को कुरुक्षेत्र में गीता का उपदेश दिया। पंजाबी में भगवान श्री कृष्ण ने अर्जुन नु कुरुक्षेत्र विच गीता दा उपदेश दिता। पंचमं वाक्यमस्ति श्रीमद् भगवद गीतायां मानव जीवनस्य सर्वासां समस्यानां समाधानं प्राप्यते। पांचवा वाक्य है श्रीमद् भगवद गीता में मानव जीवन की सभी समस्याओं का हल मिल जाता है। पंजाबी में श्रीमद् भगवद गीता विच मानव जीवन दी सारियां समस्यावां दा हल मिल जांदा है। धन्यवादाः। निश्चितमेव अयं संगमः स्यात् ज्ञानवर्धकः। श्रोतारः, साम्प्रतम् आन्वीक्षकी प्रभागान्तर्गतं मई मासस्य तृतीये सप्ताहे इतिहासे घटितानां घटनानां विवरणम् अथ राष्ट्रियान्ताराष्ट्रिय दिवस सम्बद्ध सूचनान् च प्रस्तुतं करोमि। श्रूयन्ताम्। 96-नवदशतमे वर्षे मई मासस्य 16 दिनाङ्के अटल बिहारी वाजपेयी वर्यः भारतस्य 10म प्रधानमन्त्रित्वेन चितः आसीत्। गतशताब्द्याः 74तमे वर्षे मई मासस्य 18 दिनाङ्के भारतेन पोखरण इत्यत्र स्वप्रथमं परमाणु परीक्षणं कृतमासीत्। मई मासस्य 15 दिनाङ्कम् अन्ताराष्ट्रिय परिवार दिवसत्वेन आमान्यते। तत्रैव 17 दिनाङ्कम् विश्व दूरसञ्चार दिवसत्वेन आमान्यते। अपि च 18 दिनाङ्के अन्ताराष्ट्रिय संग्रहालयः दिवसो वर्तते। सहृदयाः श्रोतारः, संस्कृत साप्ताहिकी इति कार्यक्रममालक्ष्य भवन्तः स्वकीयान् विचारान् प्राकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् अन्तर्जालीय सम्पर्कसूत्रमस्ति sanskritasaptahiki@gmail.com अर्थात् sanskritasaptahiki@gmail.com। अयि श्रोतृजनाः, अधुना तु कालः समायातः प्रस्थानवेलायाः। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकमङ्कम् आदाय पुनः उपस्थास्यामः। तावत् सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। नमो नमः।